केवलाष्टकं मधुरं मधुरेभ्योऽपि मङ्गलेभ्योऽपि मङ्गलं पावनं पावनेभ्योऽपि हरेर्नामेव केवलम् आब्रह्मस्तम्भपर्यन्तं सर्वं मायामयं जगत् सत्यं सत्यं पुनः सत्यं हरेर्नामैव केवलं स गुरुः स पिता चापि सा माता बान्धवोऽपि सह शिक्षये चेत् सदा स्मर्तुं हरेर्नामैव केवलं निश्वासे न हि विश्वासः कदा रुद्धो भविष्यति कीर्तनीयमतो बाल्याद् वरेर्नामैव केवलं हरिः सदा वसेत् तत्र यत्र भागवता जनाः गायन्ति भक्तिभावेन हरेर्नामैव केवलम् अहो दुःखं महादुःखं दुःखात् दुःखतरं यतः काचार्थं विस्मृतं रत्नं हरेर्नामैव केवलं दीयतां दीयतां कर्णे नीयतां नीयतां वचः गीयतां गीयतां नित्यं हरेर्नामैव केवलं तृणीकृत्य जगत्सर्वं राजते सकलोपरि चिदानन्दमयं शुद्धं हरेर्नामैव केवलम् इति केवलाष्टकस्तोत्रम्।